पूजयामि आव्यामे स्थापयामि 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 पूजयामि एतावानस्य महिमा तो जायाश पूर्वकः पादोस्य मृतं दिवे त्रिपार्धूर्ध्वोदयेत् पूर्वकः पादोस्येह भवत् पुनः ततो विक्रमं विक्रामस्सासनानसने अभि ततो विराट जायत विराजो अधिपूर्वकः सजातो अत्यरिषद पश्चात् भूमिमतो पुरः समृद्धं मृगराज्यं पशोस्ताचक्रे वायव्या नारण्या ग्राम्या चजे तस्मात् ज्ञास्रवौतरिचः सामान्यजिले चन्दागुंसजिले तस्मादजायता तस्मादस्वाजायन्त जे केशो वयादतः गावो हजिजिले तस्माजाता जावयः तं जगं वरैर्भोक्षन् पुरुगं जातमकृतः तेन अयजन्त चाद्यारिकयश्चे जद्पुरुगं व्यदधो कदिदाव्यकल्पयन्न मुखं किमस्यासिन् किं बाहु किमूरोपादाव चेते ब्राह्मणो समुखमासि अजन्यः कृतः ऊरोदादश जद्वैस्यः पदव्याङ्गुंसूत्र अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत सूत्रान्ताय प्राणसमुखादग्निर्जायत सेदन्तरिक्षं शेष्णोर्द्योः समव्रतता पदव्यां भूमृतिसा सूत्रात्ता लोकान्नकल्पयन्ना जत्पुरुषेण विकादेवाजि दाज्यं ग्रीक्मयद्महाशरदवेः सप्तास्यासन् परिदयश्रेः सप्तसमिदः कृताः देवाजिज्ञन्तन्वाना अवदनन् पुरुगं पशोग्मा जिज्ञेन जिगमयन् वास्तानि धर्माणि प्रथमान्या सन्नादेहनाकं महिमानः सचन्द्रपूर्वे साध्याः सन्ति देवाः व्याः संवृतः पृथ्वेरसाश्च विश्वकर्मणः समव्रतताग्रे तस्य तुष्टाविदद्रूपमे त्रितन्मर्तस्य देवत्वं नमग्रे वेदाहमेतं पुरुखं महान्तमाद्यवर्णं तमसः परस्तात् तमेव विद्वाद्यमृतमे यः पन्था विद्यते नाय प्रजापतिशरधिगर्भे अन्तर्जायमानो बहुधा विजायते तस्य जोनेन पारिवस्यन्तधीरा भुवनानि विश्वाजो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वोर्जयो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मण जनयन्तो देवा अग्रे न ध्रुवन्नाजस्वे ब्राह्मणो विद्यादस्य देवा असन्वसे श्रेष्ठते लक्ष्मीश पत्न्यां बहोरात्रे नक्षत्राणि रूपश्नो व्यातं स्नन्निखाणा मुम्मैखाणा सर्वलोकं मैखाणः उम्मान् रुद्रमन्यवतो तैकवे नमः बाहुप्रमुदते नमः जाते शिवा तनोरघोरा पापकासने तया नस्तन्वा सन्तमया गिरिसन्ता विचाकसे जा